नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। रामः सख क्वापि दिने कामद भगवन् गतो भवान् विपिनं सोनुभिरपि गोपानां धेनुभिरभि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे। जानन्नप्यविजानन्निव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य दन्वन् सङ्घं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतमन्वमन्यथा भगवन्। कल्पितविजेतृवहने समरे परयूतकं स्वदयिततरं श्रीधामानमधत्ताः पराजितो भक्तदासतां प्रथयन्। एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजितप्रलम्बो जहारतं दूरतो भवद्भीत्या। त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागात् यद्रूपात् स हि बलोऽपि चकितोऽभूत्। उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदृष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः। आलम्बो भुवनानां प्रालम्बं निधनमेवमारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। त्वयि विहरणलोले बालजालैः प्रलम्ब प्रमथनसविलम्बे धेनवस्वैरचाराः तृणकुतुकविनिष्टाः दूरदूरं चरन्त्यः किमपि विपिनमैषी काख्यमीशां बभूवुः। अनधिगतनिदाघ क्रौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णाः ऊष्मलग्रीष्मताप प्रसरविसरदम्भ स्याकुलास्तम्भमापुः। तदनु सहसहायै दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्यसञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवति हि सर्वतोऽग्निजृम्भे सकलहरितिदीप्ते घोरभाङ्कारभीमे शिखिनि विहतमार्गाः अर्धदग्धा इवार्ताः। अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम्। अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्व नु दवदहनोऽसौ कुत्र मुञ्जाटवीसा सपदि ववृतिरेते हन्त भाण्डीरदेशे। जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो। बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरपाटलादि प्रसवनिकरमात्र ग्राह्यघर्मानुभावे त्वयि विमुखविमोचैः तापभारं वहन्तं तव भजन वदन्तः पङ्कमुच्छोषयन्तं तव भुजवदुदञ्चत् भूरि तेजः प्रवाहं तपसमयमनैषीः यामुनेषु स्थलेषु तदनु जलदजालैः त्वद्वपुस्तुल्यभाभिः विकसदमलविद्योत् पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारी स्फुटकुटजकदम्भ स्तोमपुष्पाञ्जलिं च प्रविदधधनुभेजे देवगोवर्धनोऽसौ। अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द। त्वद्वपुन्नवकलायकोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्षसं मुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसाक्रमात् तद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः तद्विलासकथयाभिरेमिरे। काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिकां मारबाणधुतखेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितं वेणुरन्दतरळाङ्गुलीदलं तालसञ्चलितपादपल्लवं तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुहुरङ्व्रजाङ्गनाः निर्विशङ्क भवदङ्गदर्शिनीः खेचरी खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो भत कृतं दुराशयेति आकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्थमङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम्। रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्नतस्यान्न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द। मदनातुरचेतसोन्महं भवदङ्घ्रिद्वयदास्य काम्यया। यमुनातटसीम्नि सैकते तरलाक्षो गिरिजां समार्चिचन् तव नाम कथारथासमं सुदृशः पातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितव्रताः तरलाक्षीरभिवीक्ष्यता भवान् करुणां मृदुलो नदीतटं समयासी तदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुना जलखेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपया नमिताननास्वथो वनिता स्वं वरजालमन्तिके निहितं परिगृह्य भूरुहो विटपं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वः सुदृशो यथा यथम् इति नर्म मृदुस्मिते त्वयि ब्रुवति व्यामुमुहे वधूजनैः अयि जीवचिरं किशोर न स्तव दासीरवशीकरोषि किं प्रदिशाम्भरमम्बुजेक्षणेति उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्ष्यताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदा मुदा विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरं यमुना पुलिने स चन्द्रिकाः क्षणदा इत्यफलास्त्वमूचिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्दिवचो मृगीदृशः प्रणयादयि वीक्ष्य वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः इति नन्मनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकला मया बलिम्। नारायणाखिलगुरो भगवन् नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्द। ततश्च वृन्दावनतोऽतिदूरतो वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गना कदम्बकानुग्रहणाग्रहं वहन् ततो निरीक्ष्या शरणे वनान्तरे किशोरलोकं क्षुधितं तृषाकुलम् अदूरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयोदि दिव्याचनायतान् गतेष्वथो तेष्वभिधायतेभिधा कुमारकेष्वोदनयाचिषु प्रभो श्रुतिस्थिरा अप्यभिनिन्युरश्रुतिं न किञ्चिदूचुश्च महीसुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समाययोर्युक्तमिदं हि यज्वसु चिरादभक्ता खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते निवेदयध्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुलायिमाः इति स्मितार्द्रं भवतेरिता गताः ते धारकादारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोजरसं प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोलपिञ्चं चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयं तताः तदा च काचित् त्वदुपागमोद्यता गृहीतहस्ता दयितेन यज्वना। तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ। आदाय भोज्याननुगृह्यताः पुनः त्वदङ्गसङ्गस्पृहयोज्झतिर्गृहं विलोक्य यज्ञाय विसर्जयन्निमाः चकर्त भर्तुर्न पितास्त्वगर्हणान्। निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वमभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्धि मे गदान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। कदाचिद्गोपालान् विहितमखसम्भारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुध्वंसितुमनाः विजानन्यप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छ को वायं जनक भवतामुद्यम इति। बभाषे नन्दस्त्वां सुतननु विधेयो मघवतः मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणावर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशवः। इति श्रुत्वा वाचं पितुरयि भवानाह सरसं धिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते। इदं तावत् सत्यं तदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टाः ननु धरणिदेवाक्षितितले ततस्तेऽप्याराध्याः इति जगदिदत्वं निजजनान्। भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमददुरुच्चैक्षितिभृते व्यधुप्रादक्षिण्यं सुभृशमनमन्नादरयुताः त्वमादशैलात्मा बलिमखिलमाभीरपुरतः। अवोचश्चैवं तान् किमिह विततं मे निगदितं गिरेन्द्रो नन्वेषः स्वबलिमुपभुङ्क्ते स्ववपुषा। अयं गोत्रो गोत्रा दिशि च कुपिते रक्षितुमलं समस्तानित्युक्ताः जहृषुरखिला गोकुलजुषः। परिप्रीता याताः खलु भवदुपेता व्रजजुषो व्रजं यावत्तावत् निजमखविभङ्गं निशमयन् भवन्तं जानन्यप्यधिकरजसा क्रान्तहृदयः न सेहे देवेन्द्रः त्वदुपरचिदात्मोनतिरपि मनुष्यत्वं यातु मधुभिदपि देवेष्वविनयं विधत्ते चेनष्ट सृदश सदसां कोऽपि महिमा। ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिल मघवा दुर्मदनिधिः। त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयमभ्रे भगमनः। प्रतस्तेनैरन्तर्दहनमरुदाद्यैर्विहसितो भवन्माया नैव त्रिभुवनपते मोहयति कं। सुरेन्द्रक्रुद्धश्चेत् द्विजकरुणया शैलकृपयापि अनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपान्। अहो किन्नायातो गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन् मम गदान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। ददृशिरे किल तक्षणमक्षत स्तनितजृम्भितकम्पितदिक्तटाः सुषमया भवदङ्गतुलां गताः व्रजपदोपरिवारिधरास्त्वया। विपुलकरकमिश्रैः तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजित शृण्वन् मा बिभीतेत्यभाणीः। कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्ध्या को नु वः संशयोऽस्मिन् इति सहसितवादी देवगोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालदोर्भ्यां। तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रात् धेनुगोपानधस्थात् उपनिधदधत्ताः हस्तपद्मेन शैलं। भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनु एकहस्तेन कण्डू यति सति पशुपालाः तोषमैषन्त सर्वे। अतिमहान् गिरिरेष तु वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलन्विति त्वधवलोकिभिराकथि गोपकैः। अहह दास्यममुष्यवटोर्गिरिं व्यतितबाहुरसाववरोपयेत् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत्। अचलति त्वयि देवपदात्पदं गलितसर्वजले च घनोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितधी समुपाद्रवत्। शम उपेयुषि वर्षभरे तदा पशुपधेनुकुले च विनिर्गते भुवि विभो समुपाहितभूधरः प्रमुदितैः पशुपैः परिरेभिषे। धरणिमेव पुरा धृतवानसि क्षितिधरो धरणे तव कश्रमः इति नुतस्त्रिदशैर्कमलापते गुरुपुरालय पालय मां गदात्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन्। गर्गोदितो निर्गदितो निजाया वर्गायता तेन तव प्रभावः पूर्वाधिकस्त्वय्यनुरागयेषाम् ऐधिष्टतावद्बहुमानभारः। ततो वमानोदिततत्त्वबोधः सुराधिराजः सह दिव्यगव्या उपेत्य दुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते। स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चत्। ऐरावतोपाहृतदिव्यगङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षः। जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः। नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात्। कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमघाः पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः। ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्त्वक्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः। हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यस्त्वमदीदृशस्तान्। स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना खलु गोपसङ्घाः त्वयैव भूमन् पुनरुद्धृतास्ते। करबदरवदेवं देवकुत्रावतारे परपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि माम् आमगेभ्यः। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमथ साधयितुं प्रवृत्तः। सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापूरयो मुरलिकां यमुना वनान्ते। सम्मूर्च्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्च्छयन्तमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः। तागेहकृत्य निरतास्तनयप्रसक्ताः कान्तोपसेवनपरास सरोरुहाक्ष्यः सर्वं विसृज्य मुरळीरवमोहितास्ते कान्तारदेशमयिकान्ततनूं समेताः। काश्चिन्निजाङ्गपरिभूषणमादधानाः वेणुप्रणादमुपकर्ण्य कृतार्धभूषाः त्वामागता ननु तथैव विभूषिताभ्यः ता एव संरुचिरे तव लोचनाय। हारं नितम्बभुवि काचन धारयन्ती काञ्चीं च कण्ठभुवि देव समागता त्वां हारित्वमात्मजघनस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुखी विशेषात्। काचित् कुचे पुनरसज्जितकञ्चुलीका व्यामोहतः परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपमप्रणयातिभार राज्याभिषेकनिधये कलशीधरेव। काश्चिद्गृहात् किल निरेतुमपारयन्त्यः त्वामेव देव हृदये सुदृढं विभाव्य देहं विधूय परचित्सुखरूपमेकं त्वामाविशन् परमिमाननुधन्यधन्याः। जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गताः परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रममश्नुवीय। अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितार्द्रवधनः करुणावलोकी निःसीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्य हर मे पवनेश रोगान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। उपयातानां सुदृशा कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगाथ वाममिव गगनगतं मुनिनिवहं श्रावयितुं जगिथ कुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणी एणीदृशः परं दीनाः मामा करुणा सिन्धो परित्यजेति अतिचिरं विलेपुस्ताः तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुना पुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलसत् सुन्दरयमुना तटान्तवीथीषु गोपीजनोत्तरीयैः आपादितः संस्तरो निषीदस्त्वं सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वं अङ्गनालोकमाकुलीचकृशे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभोरसविवश स्वान्तानां कान्तसुभ्रुवाम् अदधाः कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोजं नन्दसुतत्वां त्रिजगत्सुन्दरम् उपगूह्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्ग्रमे विचित्रमिदं राधातुङ्गपयोधर साधुपरीरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्द। स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापोर्मदमम्बुजाक्ष्यः निलीयते सौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वा कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः। राधाभिधाता वद जातगर्भाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी। तिरोहितेऽथ त्वयि जाततापाः समं समेता कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारं। हा चूत हा चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादितास्त्वप्रवणा विलेपुः। निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणी चकार। त्वदात्मिकास्ता यमुना तटान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमुक्तां ददृशुश्च राधां। ततः समं ता विपिने समन्तात् तमोऽवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते भृशं विलेपुश्च जगुर्गुणांस्ते। तथा व्यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहन मोहनात्मा त्वं प्रादुरासीरयि मन्दहासे। सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्वत्सहसा तदानीं किं किं न चक्रुप्रमदातिभारात् सत्त्वं गदात् पालय मारुतेश। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुला कृष्णा पङ्कजेक्षणा अमृतधारया कृष्णा सम्प्लुता इव स्तिमिततां ददू कृष्णा त्वत्पुरोगताः। तदनु काचना कृष्णा त्वत्कराम्बुजं सपदि गृह्णति कृष्णा निर्विशङ्कितं घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तस्तुषीचिरं तव विभो परा कृष्णा कोमलं भुजं निजगलान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णा प्राणमारुतं प्रतिनिरुन्धति कृष्णा वाति हर्षुला। अपगतत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितं प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे निदधति गता कृष्णा पूर्णकामता। विकरुणो वने कृष्णा संविहाय माम् अपगतोऽसि का कृष्णा त्वामिह स्पृशेत् इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान्। इति मुदा कुलैः कृष्णा वल्लवीजनैः सममुपागतो कृष्णा यामुने तटे मृदुकुचाम्बरैः कृष्णा कल्पितासने घृसृणभासुरे कृष्णा पर्यशोभताः। कतिविधा कृपा कृष्णा केऽपि सर्वतो धृतदयोदया कृष्णा केचिदाश्रिते कतिचिदीदृशा कृष्णा मादृशेष्वपीति अभिहितो भवान् कृष्णा वल्लवीजनैः। अयि कुमारिका राधे नैव शङ्क्यतां कठिनता मयि राधे प्रेमकातरे मयि तु चेतसो राधे वोऽनुवृत्तये कृतमिदं मये राधेत्यूचिवान् भवान्। अयि निशम्यतां कृष्णा जीववल्लभाः प्रियतमो जनो कृष्णा नेदृशो मम तदिह रम्यतां कृष्णा रम्ययामिनीषु अनुपरोधमे कृष्णात्यालपो विभो। इति गिराधिकं कृष्णा मोदमेधुरैः व्रजवधूजनैः कृष्णा साकमारमन्। कलितकौतुको कृष्णा रासखेलने गुरुपुरीपते कृष्णा पाहि मां गदात्। गुरुपुरीपते कृष्णा पाहि मां गदात्। गुरुपुरीपते कृष्णा पाहि मां गदात्। केशपाशधृतपिञ्चिका वितति सञ्चरन् मकरकुण्डलं हारजालवनमालिकाललितमङ्गरागघनसौरभम् पीतचेलधृतकाञ्चिकाञ्चितमुदञ्चदंशुमणिनूपुरम् रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे। तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डलेऽथ परिमण्डले अन्तरा सकलसुन्दरी युगलमिन्दिरारमणसञ्चरन् मञ्जुलां तदनुरासकेलिमयि कञ्चनाभसमुपादधा। वासुदेव तव भासमानमिह रासकेलिरससौरभम् दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला। वेषभूषणविलासपेशलविलासिनी शतसमावृता नाकतो युगपदागता वियति वेगतोत सुरमण्डली। वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृततालमेलनमनोहरम् पाणिसङ्क्वणितकङ्कणञ्च मुहुरं सलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम्। श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तनेथ ललिताङ्गहारलुलिताङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदां कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोह सवधूकुलम्। स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव तान्तिभारमुकुलेक्षणा। काचिदाचलितकुन्तला नवपटीरसारघनसौरभम् वञ्चनेन तव सञ्चुचुम्भभुजमञ्चितोरुपुलकाङ्कुरा। कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम्। इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य तधुरङ्गना किमु न सम्मदोन्मददशान्तरम्। गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्मसम्मदरसाकुला सदसि केवलं न ऋतुरङ्गना। नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुली ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे। मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केलिसंमृदितनिर्मलाङ्गनवघर्मलेश सुभगात्मना। मन्मथा सहन चेतसां पशुपयोषितां सुकृतचोदित स्तावदा कलितमूर्तिराददितमारवीरपरमोत्सवान्। केलिभेदपरिलोलिताभिरतिलालिताभिरभलालिभिः स्वैरमीशननुसूरजापयसि चारुनाम विहृतिं व्यधाः। काननेऽपि च विसारिशीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी शतविमोहनम्। कामिनीरितिः यामिनीषु खलु कामनीयकनिधे भवान्। पूर्णसम्मदरसार्णवं कमपि योगिगम्यमनुभावयन्। ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन्। भक्तलोकगमनीयरूप कमनीय कृष्ण परिपाहि मां। भक्तलोकगमनीयरूप कमनीय कृष्ण परिपाहि मां। भक्तलोकगमनीयरूप कमनीय कृष्ण परिपाहि मां। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। इति त्वयि रसाकुलं रमितवल्लभे वल्लभाः कदापि पुरमम्बिका कामितुरम्बिका कानने समेत्य भवता समं निशि निशीव्य दिव्योत्सवं सुखं सुषुपुरग्रसीत् व्रजपमुग्रनागस्तदा समुन्मुखमतोन्मुखैः अभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरीं। सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनिन् क्वचिदपाहसं त इह मां व्यधुर्वाहसं भवत्पदसमर्पणाद् अमलतां गतोऽस्मीत्यसौ स्तुवन् निजपदं ययौ व्रजपदं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारधनदानुग सखिलशङ्खचूडो बलाः अतिद्रुतमनुद्रुतस्तमतमुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्या ददाह। दिनेषु च सुहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाम् अमृतपारणादायिनं विचिन्त्य किमुनालपन् विरहतापिता गोपिकाः। भोजराजभृतकस्त्वत कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्टुनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोथ जगति धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमाशु परिघूर्ण्य पशूनां छन्दसां निधिमवाप भवन्तं तुङ्गशृङ्गमुखमाश्वभियन्तं सङ्गृह्य रभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्न मदयः सुरलोकं चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिवृषस्तिरुर्व्या वर्धते च वृषचेतसि भूयान् मोद इत्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेदी इत्थमातः सितैर्सह गोपैः गेहगस्त्वमववात पुरेश। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेषि तुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः। गन्धर्वतामेष गतोऽपि वृक्षैः नादे समुद्वेजित सर्वलोकः। भवद्विलोकावधिगोपवाटीं प्रमर्द्य पापः पुनरापतत्वां तार्क्ष्यापिताङ्घ्रेस्तव ताक्ष्य एषः चिक्षेपवक्षो भुवि नामपादं। भृगोपदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात्। प्रवञ्चयन्नस्य खुरां चलं द्राक् अमुञ्च चिक्षेपिथ दूरदूरं। सम्मूर्छितोऽपि ह्यतिमूर्छितेन क्रोधोष्मणा खादितुमादृतस्त्वां। त्वं वाहदण्डे कृतधिश्च वाहा दण्डं न्यधास्तस्य मुखे तदानीं। तद्वृद्धिरुद्धश्वसनो गतासुः सप्तीभवन्नप्ययमैक्यमागात्। आलम्भमात्रेण पशोऽसुराणां प्रसादके नूत्न इवाश्वमेधे। कृते त्वया हर्षवशा सुरेन्द्राः त्वां तुष्टुवुः केशवनामधेयं। कंसायते शौरिसुतस्त्वमुक्त्वा तं तद्वधोक्तं प्रतिरुध्य वाचा। प्राप्तेन केशीक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः। कदापि गोपैः सह काननान्ते निलायनक्रीडनलोलुपं त्वां मयात्मजप्रापदुरन्तमायो व्योमाभिधो व्योमचरोपरोधि। स चोरपालायितवल्लभेषु चोरायितो गोपशिशून् पशुंश्च गुहासु कृत्वापि दधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितो भूत्। एवं विधैश्चाद्भुतकेलिभेदैः आनन्दमूर्च्छामतुलां व्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवनेश पायाः। नारायण अखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदयः स हि गान्धिनेयम्। आहूय कार्मुकमखच्छलतो भवन्तम् आनेतुमेन महिनो दहिनाथशायिन्। अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाक्षितिपालभीत्या। तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार। सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणांस्त्वयि धार्यमाणम्। आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात्। द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम्। किं वक्षते स खलु मां क्व नु वीक्षितः स्यात्। इत्थं निनाय स भवन्मयमेव मार्गम्। भूयक्रमादभिविशन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्च सुराभिवन्द्यम्। आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापन पङ्कजाक्ष। पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्ववेष्टत भवच्चरणाकितेषु। किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्। सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि। पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्मयासीत्। तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुविमोध्वमन्तं सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मिदार्द्रवदनौ स युवां ददर्श। दूराधताः समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोऽथ गृहं निनेथ। नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्य वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः। चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। निशमय्य तवाथयानवार्तां भृशमात्राः पशुपालबालिकास्ताः किमिदं किमिदं कथं वितीमाः समवेता परिदेवितान्यकुर्वन्। करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः। बत न किमु दैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः। चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम्। अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः। अमृताम्बुनिधौ निमज्जयिष्ये धृतमिथ्याश्वसितावधूरकार्षीः। सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः। मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः। अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमातृमृगं विषण्णवृक्षं समतीतो यमुना तटीमयासीः। नियमाय निमज्जवारिणि त्वाम् अभिवीक्ष्याथ रथेऽपि गान्धिनेयः। विवशो जनि किं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात्। पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे। अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके। सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः। अविलोक्य पुनश्च हर्षसिन्धौ ननु वृत्त्या पुलकावृतो ययौ त्वां। किमु शीतलिमा महाजले यत् पुलकोऽसाविति चोदितेन तेन। अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द। सम्प्राप्तो मथुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैः यातः पुरीमीक्षितुं प्रापो राजपथं चिरश्रुतिधृत व्यालोककौतूहल स्त्रीपुंसोद्यदगण्यपुण्यनिगलैः आकृष्यमाणोऽनु किम् त्वत्पादद्युतिवत्सरागसुभगाः त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोला भवद्दृष्टिवत् हारिण्यस्त्वदुरस्थलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योलसिता कचौघरुचिवत् राजत्कलापाश्रिताः। तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकं कञ्चित् पटिं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृथाः सोऽप्यापपुण्यां गतिं भूयो वायकमेकमायतमतिं तोषेण वेशोचितं दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मना मालाभिस्तभकैस्तवैरपि पुनर्मालाकृतमानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनापति पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमदधाः तस्या महान्तं हृदि चित्तस्तां ऋजुतामथ प्रतयितुं गात्रेऽपि तस्या स्फुटं गृह्णन्मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चिद्ददते स्वशक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं भतः यतोऽद्य विपुलाम् आर्तिं व्रजामि प्रभो एष्यामीति विमुक्तयापि भगवन् आलेपदात्र्या तया दूरात् कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमिति त्वदागममः हर्षोल्ललद्देवकी वक्षोजप्रगलत्पयोरसमिषा त्वत्कीर्तिरन्तर्गता। आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैः दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः प्रागृह्णा समरोपय किल समा क्राङ्क्षीरभाङ्क्षीरपि। श्वक्कं सक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपतुस्तुदरी कोदण्डखण्डध्वयी चण्डाभ्याहतरक्षिपूरुषरवैः उत्कूलितो भूत्वया शिष्टै दुष्टजनैश्च दुष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिका श्रीधाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतार्य कार्यघटनात् वातेश संरक्ष माम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्दा गोविन्दा। प्रातः सन्त्रस्तभोज क्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्चान् अभिययुषि गते नन्दगोपेऽपि हर्म्यं कंसे सौधाधिरूढे त्वमपि सह बलश्चानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीडम्। पापिष्टा पेहि मार्गात् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोदात् अधिकजवजुषा हस्तिना गृह्यमाणः। केली मुक्तोत गोपी कुजकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्या लीयथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि। हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडानापात्य भूमौ पुनरभिपततः तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलगमहितमः मौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरचितं राधिकायै दिशेति। गृह्णानं दन्तमंसे युतमतहलिना रङ्गमङ्गाविशन्तं त्वामङ्गल्याङ्गभङ्गी रभसहृतमनो लोचना वीक्ष्य लोकाः। हंहो धन्यो हि नन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्ये क्षणास्मस्त्रिजगति वयमे वेति सर्वे शशंसुः। पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं विलासीः न खलु बहुजनैर्तावदा वेदितो भूः। दृष्ट्वा त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दापि पापाः सरसमभिजगो त्वत्कृतानि स्मृतानि। चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे झटझटिति मिथो मुष्टिपातातिरूक्षम्। उत्पातापातनाकर्षणविविधरणान्यासतां तत्र चित्रं मृत्यो प्रागेव मल्ल प्रभुरगमदयं भूरिशो बन्धमोक्षान्। आधिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाणे तदानीं। चाणूरं तं करोद्भ्रामणविगलदसुं पोथयामासिथोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमतहलिना नष्टशिष्टैदधावे। कंसः संवार्यतूर्यं खलमतिरविधन् कार्यमार्यान् पितृंस्तान् आहन्तुं व्याप्तमूर्तेस्तव च समशिषत् दूरमोत्सारणाय। रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चमञ्चन्नुदञ्चते खड्गव्यावल्गदुस्सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम्। सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्या पात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः। किं किं भूमस्तदानीं सततमपि भिया त्वद्गतात्मा सभेजे सायुज्यं त्वद्वधोत्था परमपरमियं वासना कालनेमेः। तद्भ्रातृन्नष्टविष्ट्वा द्रुतमदपितरौ सन्नमन्नुग्रसेनं। कृत्वा राजानमुच्चै यदुकुलमखिलं मोदयन् कामदानैः। भक्तानामुत्तमं चोद्दवममरगुरोः आप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगाः नादयन् पाञ्चजन्यम्। स्मृत्वा स्मृत्वा पशुपशुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवं तं। किञ्च मुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन्। त्वन्माहात्म्यप्रथिमपिशुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहुसरमया मासनन्दं यशोदा। प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्यासमीयुः। दृष्ट्वा चैनं त्वदुपमगसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि। रुद्धालापा कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन्निजपुरभिधाम् अप्लयं विस्मरन्त्यः। श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसदृशां हाहरे नाथपायाः। आश्लेषाणाम् अमृतवपुषो हन्त ते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा। रासक्रीडा लुलितललितं विश्लतत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं। कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वां विलेपुः। एवं प्रायैर्विवशवचनैः आकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोऽथ विज्ञानगर्भैः। भूयस्ताभिर्मुदितमतिभिः त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि। त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तेव प्रसरति मिथः सेवचोत्स्वापलापाः। चेष्टाप्रायस्त्वदनुकृतयः त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहमधिकं विस्मयादुद्धवोऽयं। राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव। इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षीम्। एष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः। ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो व स्यात् इति तव गिरा सोकरो निर्व्यथास्ताः। एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा। किं शास्त्रौघै किमिह तपसा गोपिकाभ्यो नमोऽस्तु। इत्यानन्दाकुलमुपगतं गोपुकादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि माम् आमयौघात्। नारायणाखिलगुरु भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द। सैरन्ध्यास्तदनुचिरं स्मरातुरायाः यातो भूसुललितमुद्धवेन सार्धम् आवासं त्वदुपमगोत्सवं सदैव ध्यायन्त्या प्रतिदिनवाससज्जिकायाः। उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरा विविधमाननमादधती मुदा रहसि तां रमया च कृशे सुखम्। पृष्ट्वा वरं पुनरसौ अवृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेद्बुध एव कामं सामीप्यमस्त्वनिशमित्यपि नाब्रवीत् किम्। ततो भवान् देव निशासु कासुचित् मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदात् सात्वततन्त्रविद्बभौ। अक्रूरमन्दिरमितोऽथ बलोद्धवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन एनं विसृज्य विपिनागतपाण्डवेय वृत्तं विवेदित तथा धृतराष्ट्रचेष्टाम्। विघाता जामातुः परमसुहृदो भोजनृपतेः जरासन्धेरुन्धत्यनवधिरुषान्धेत मथुरा रथाधैधौलब्धैः कतिपयबलस्त्वं बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृताः। बद्धं बलादथ बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचिथैनं निःशेषदिग्जयसमाहृतविश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीं। भग्नः सलग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यधितषोडशकृत्व एवम् अक्षौहिणी शिव शिवास्य जगन्ध विष्णो सम्भूय सैकनवतित्रिशतं तदानीम्। अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरोथ यवनं यवनत्रिकोट्या त्वष्ट्रा विधाप्य पुरमाशु पयोधिमध्ये तत्राथ योगबलतः स्वजनाननैषीः। पद्भ्यां त्वं पद्ममाली चकित इव पुरात् निर्गतो धावमानो म्लेचेशेनानुयातो वधसुकृतविहीनेन शैलेन लैषीः। सुप्तेनार्घ्याहतेन द्रुतमथ मुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्तः सुललितवपुषा तस्थिषे भक्तिभाजे। ऐक्ष्वाकोऽहं विरक्तोऽस्मखिलनृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तं वरविततिषु तं निःस्पृहं वीक्ष्य हृष्यन्। मुक्तेस्तुल्यां च भक्तिं धृतसकलमलां मोक्षमप्याशु दत्त्वा कार्यं हिंसा विशुद्ध्यै तप इति च तदा प्राथलोकप्रतीत्यै। तदनु मथुरां गत्वा हत्वा च मों यवनाहृतां मगधपतिना मार्गे सैन्ये पुरेव निवारितः। चरमविजयं दर्पा यास्मै प्रदाय पलायितो जलधिनगरीं यातो वातालयेश्वर पाहि माम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। त्रिदिववर्धकिवर्धितकौशलं त्रिदशदत्तसमस्तविभूतिमत् जलधिमध्यगतं त्वमभूषयो नवपुरं वपुरञ्चितरोचिषा। ददुषिरेवत भूभृतिरेवते हलभृते तनया विधिशासनात् महितमुत्सवघोषमपूपुषः समुदितैर्मुदितैः सह यादवैः। अथ विदर्भसुतां खलु रुक्मिणीं प्रणयिनीं त्वयि देव सहोदरः स्वयमदित्सत चेदिमहीभुजे स्वतमसा तमसाधुमुपाश्रयन्। चिरधृतप्रणया त्वयि बालिका सपदि काङ्क्षितभङ्गसमाकुला तव निवेदयितुं द्विजमादिशत् स्वकदनं कदनङ्गविनिर्मितम्। द्विजसुतोऽपि च तूर्णमुपाययौ तव पुरं हि दुराशदुरासदं मुदमवाप च सादरपूजितः स भवता भवतापहृता स्वयं। स च भवन्तमवोचत कुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया निजधीरता रहितया हितया प्रहितोऽस्म्यहं तव कृतास्मि पुरैव गुणैरहं हरति मां किल चेदि नृपोऽधुना। अयि कृपालय पालय मामिति प्रजगदे जगदेकपते तया। अशरणां यदि मां त्वमुपेक्षसे सपदि जीवितमेव जहाम्यहम् इति गिरासुतनोरतनोद्भृशं सुहृदयं हृदयं तव कातरम्। अकथयस्त्वमथैनमये सखे तदधिका मम मन्मथवेदना नृपसमक्षमुपेत्य हराम्यहं तदयितां दयितामसि ते क्षणा। प्रमुदितेन च तेन समं तदा रथगतो लघुकुण्डिनमेयिवान् गुरुमरुत्पुरनायक मे भवान् मितनुतां तनुतां निखिलापदाम्। बलसमेतबलानुगतो भवान् पुरमगाहत भीष्मकमानितः द्विजसुतं त्वदुपागमवादिनं धृतरसा तरसा प्रणनामसा। भुवनकान्तमवेक्ष्य भवद्वपुः नृपसुतस्य निशम्य च चेष्टितं विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निशा। तदनुवन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता। कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरं मुहुरयाचत तत्पदपङ्कजे निपतिता पतितां तव केवलं समवलोककुतूहलसङ्कुले नृपकुले निभृतं त्वयि च स्थिते। नृपसुता निरगाद्गिरिजालयात् सुरुचिरं रुचिरञ्जितदिङ्मुखा भुवनमोहनरूपरुचा तदा विवशिताखिलराजकदम्बया। त्वमपि देवकटाक्षविमोक्षणैः प्रमदया मदया च कृशे मनाक्। क्वनुगमिष्यसि चन्द्रमुखीति तां सरसमेत्य करेण हरन् क्षणात् समधिरोप्य रथं त्वमपाहृताः भुवि ततो विततो निनदो द्विषां क्वनुगतः पशुपाल इति क्रुधा कृतरणायधुभिश्च जिता नृपाः। न तु भवानुदतान्यततैरहो पिशुनकैशुनकैरिव केसरी तदनु रुक्मिणमागतमाहवे वधमुपेक्ष निबध्य विरूपयन् हृतमदं परिमुच्य बलोक्तिभिः पुरमया रमया सह कान्तया नवसमागमलज्जितमानसा प्रणयकौतुकजृम्भितमन्मथा अरमय खलु नाथ यथा सुखं रहसि तामसितां शूलसन्मुखी विविधनर्मभिरेव महर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमते किल वक्रगिरा भवान् वरतनोरतनोदतिलोलतां तदधिकैरथलालनकौशलैः प्रणयिनीमधिकं सुखयन्निमां अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द।